श्री आञ्जनेय अष्टोत्तरशतनामावलिः ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदायकाय नमः ॐ हनुमते नमः ॐ सीतादेवीमुद्राप्रदायकाय नमः ॐ अशोकवनविच्छेत्रे नमः ॐ सर्वमायाविभञ्जनाय नमः ॐ सर्वबन्धविमुक्त्रे नमः ॐ रक्षो विद्वांसकारकाय नमः ॐ परविद्यापरिहाराय नमः ॐ परशौर्यविनाशाय नमः ॐ परमन्त्रनिराकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ भीमसेनसहायकृतेने नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातदृमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपाय नमः ॐ सर्वतन्त्रस्वरूपाय नमः ॐ सर्वयन्त्रात्मिकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकारय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ॐ कपिशेननायकाय नमः ॐ भविषचतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ सञ्चलनद्वालसन्नद्धलम्बमानशिखरोज्ज्वलाय नमः ॐ गन्धर्वविद्यातत्त्वज्ञानाय नमः ॐ महाबलापराक्रमाय नमः ॐ कारागृहविमुक्ते नमः ॐ शृङ्खलाबन्धविमुक्ताय नमः ॐ सागरोत्तारकाय नमः ॐ प्रज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ केसरीसुताय नमः ॐ सीताशोकनिवारणाय नमः ॐ अञ्जनागर्भसम्भोताय नमः ॐ बालार्कसदृशाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ओम वज्रकायाय नमः ओम महाज्यतेये नमः ओम चिरंजीविने नमः ओम रामभक्ताय नमः ओम दैत्यकार्यविगाताय नमः ओम अक्षहन्त्रे नमः ओम काञ्चनाभाय नमः ओम पंचवक्त्राय नमः ओम महातपसे नमः ओम लंकिनी पंचनाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ॐ गन्धमातनशैलस्ताय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुरार्चिताय नमः ॐ महातेजाय नमः ॐ रामचूडामणिप्रदायकाय नमः ॐ कामरूपाय नमः पिङ्गलाक्षाय नमः ॐ वार्धिमैनाकपूजिताय नमः ॐ कबलीकृतमार्ताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महारावणमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागदीशाय नमः ॐ नव्याकृतिपण्डिताय नमः ॐ चतुर्बाहुवे नमः ॐ दीनबन्धुवे नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवनगाहत्रे नमः ॐ सुचये नमः ॐ वाग्मिने नमः ॐ दृढव्रताय नमः ॐ कालनेमि कालनेमिप्रमथनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्ठमदापहृते नमः ॐ योगिने नमः ॐ रामकथालोलाय नमः ॐ शीतान्वेषणपण्डिताय नमः ॐ वज्रदंशाय नमः ॐ वज्रणकाय नमः ॐ रुद्रवीर्यसमुद्भवाय नमः ॐ इन्द्रजित्प्रयोगितामोघब्रह्माश्रनिवारकाय नमः ॐ पार्थध्वजाग्रवासिने नमः ॐ शरपञ्जरविभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्प्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवाधुरन्धराय नमः इति श्री आञ्जनेय अष्टोत्तरशतनामावलिः समाप्तम्